रुद्राष्टाध्यायी स्वस्ति प्रार्थना मंत्राध्यायः हरिः ओम मा स्वस्ति न इन्द्रो वृद्धस्रावाः स्वस्ति नः पूखा विषववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पायाः पृथिव्यां पाया ओखाधिकूपायो दिव्यन्तरिक्षे पायो धाः पायसवतीः प्रदिशाः सन्तु महिजं मा विष्णो राराटमसि विष्णोः स्नपत्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विषवे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मा शिवो नामासि स्वाधीतिस्ते पिता नामस्ते अस्तु मा माहिगुंसीः निवर्तयाम्या युखेन्नाद्याय प्रजननाय राजस्पोखाय सुप्रजास्त्वाय सुवीर्जाय विश्वानि देवसवितर्दुरितानि पराशुव जद्भद्रं तन्न आशुव द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि सर्वे खां वा एखवेदानागुरसो यत्साम सर्वे खामे वैनमे तद्वेदानागुरसे नाभिखिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु।